अनर्वाणम् वृषभम् मन्द्रजिह्वम् बृहस्पतिम् वर्धजानव्यमर्कैः गाधान्यः सुरुचोजस्य देवा शृण्वन्ति नवमानस्य मर्ताः तमृत्विजा उपवाचः स सर्गो न यो बृहस्पतिः सह्यञ्जो वरा अंसि बिभ्वा भवत्स व्रते मातरिष्वा उपस्तुतिम् नमस उद्यतिम् च श्लोकैजम् सत्सविते पप्रबाहुः अस्य क्रत्वा आहन्यो ओज अस्ति भृगो न भीमो अरक्षसस्तु विष्मान अस्य श्लोको अधिबीजते पृथिव्यामत्यो नजम् सद्यक्षभृद्विचेताः मृगाडान् न चेमा बृहस्पतेरहि मायाम् ये त्वा मन्यमानाः पापा भद्रमुपजीवन्ति वज्राः न दोढ्ये ए ए, ए, ए ददासि वामम् बृहस्पते चजस इत्पिजारुम् सुप्रेतो सोजवसो न पन्था दुर्निजन्तः परिप्रेतो न मित्रः अनर्वाणोऽभिजे चक्षते व्रता अपर्णवन्त अस्थः संयम्त्व भावन यो नयन्ति समुद्रन्न स्रवतो रोधचक्राः स विद्वाङ्कुभयञ्चष्टे अन्तर्बृहस्पतिस्तर आपश्च गृध्राः एवामहस्त्वविजातस्त्वविष्मान् बृहस्पतिर्वृषबोधाजिदेवः